दशकं 28 गरलं तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नो गिरिशस्तन्निपपौ भवत्प्रियार्थं विमतत्सु सुरासुरेषु जाता सुरभिः सामृषिषु न्यधा श्रीदामन् हयरत्नमभूदते भरत्नं पितरुश्चाप्सरसः सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलः सकलोऽपि स्पृगया बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपेटिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयः सांसृतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्धत्वदपाङ्गिरवभूषिताङ्गवल्ली मणिकुण्डलपीतचेलहारप्रमुखैस्ताम् अमराधयोन्वभूषन् वर्णस्रजमातभृङ्गनादा ददती सा कुचकुम्भमन्दयाना पदशेञ्जितमञ्जुनूपुरात्वा कलितव्रीलविलासमाससाद गिरिशद्रिकिणाति सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निगिता त्वय्यनयापि दिव्यमाला वरसा तरसा ममानितैना भुवनानां जननीमनन्यभावां त्वदुरो विलसत्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अतिमोगनविभ्रमा तदानीं मदयन्ती खलु वारुणी विरागात् तमसः पदवीमदास्त्वमेनाम् अतिमाननयामः सुरेभ्यः तरुणाम्बुदसुन्दरः त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश श्रीहरे नमः नारायण अखिल गुरो भगवन् नमस्ते।